ॐ क्रां क्रीं क्रौं सः भौमाय नमः। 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 ॐ
क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः
ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः ॐ क्रां क्रीं क्रौं सः भौमाय नमः